आनंदमय त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितेजोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वादायते सर्वं जगदं तत्तलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारश्चतुर्दशनित्यो त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्त नित्यो त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चंद्रमात्म ब्रह्मभूर्भुवस्वरो गणादे पूर्वमुच्चार्य वर्णादेन्द्रनन्तरम् अनुस्वार परतरः अर्धेन्द्रशतो चारेन्द्रुक्तो एतत्त्वमनुस्वरूपो गकार पूर्वरूपो हकारो मध्यमरूपो अनुस्वारश्चान्त्यरूपो बिन्दुरुत्तररूपो नादसन्धानो संहिता सन्धिः सैषा गणेशे विद्या गणकऋषिः ऋषद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ओं गं गणपतये नमः एकदन्ताय वद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तो हस्तं वासं अंकुरधारणो रदन्तवर्धो हस्तैर्प्राणं मोषकध्वजो रक्तलम्बोदरो सर्पकर्णको रक्तवासो रक्तगन्धान्विताङ्गोक्तपुष्पैस्तुपूजितो भक्तान् देवो जगत्कारणमच्युतो आविर्भूतो नृत्यादो प्रकृत्या पुरुषात्मनो यावं ध्यायति नित्यं सजोगे योगिनाम्बरः ओं नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेत्तलम्बोदराय एकदन्ताय विक्रमनाशनाय वसुदाय श्रीवरदमूर्तये नमो नमः ओं शान्तिश्शान्तिश्शान्तिः गणानान्त्वा गणपतिगो हवामहे कविं कवेन मुखमत्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् सुर्मन्नोतभिश्चर्जातनो सहनावतु सहनोपनक्तो सह वीर्यं कर्वावहै तेजस्विनावधेतवत्वाद्विषावहै ओं शान्तिश्शान्तिश्शान्तिः एते नीलकर्णेते सहस्रमयुतं वाचावृक्षावर्चा जहन्तवे तान् यज्ञच्चमादिजा सर्वान् वजा मृत्यवे स्वाहा प्राणानां ग्रन्थः